शुक्ल यजुर्वेद माध्यंदिनी संहिता का 29वां अध्याय इस वीडियो में। ओम श्री गणेशाय नमः, श्री सरस्वत्यै नमः, श्री वेद पुरुषाय नमः, श्री गुरुचरण कमलेभ्यो नमः। हरि ओम सामिद्धो अंजन क्रेदारं मतीनां घृतमग्ने मधुमत्पिन्वामानः वाजीवहन् वाजिनञ्जात वेदो देवानां वक्षप्रियामा साधस्थं मा घृतेनाञ्जन्सम्पथो देवयानान् प्रजानन् वाज्यप्येतु देवान्ना आनुत्वा सप्ते प्रदुषाः सचन्ताग्कुस्वाथामस्मै जजमानायथे ईड्यश्च सिवन्द्यश्च वाजिन्नाशुश्च सीमेथ्यश्च सप्ते अग्निष्ट्वा देवैर्वसुभिः सजोखाः प्रीतं वह्निं वहतु जातवेदाः तीर्णं बरेहिः सुष्टरीमाजुखाणो रुप्रेत प्रथमानं पृथिव्याम्मा देवेभिर्जुक्तमदितिः सजोखाः सियोनं कृण्वाना सुविते दधातु एता उवाह सुभगा विश्वरूपा विपक्षोभिः श्रयमाणा उदातैः ऋख्वाः सतीः कवखः शुम्भमानाद्वारो देवीः सुप्रायणा भवन्तु अन्तरा मित्रा वरुणा चरन्ति मुखं जज्ञाना मभिसंविदाने उखासा वागुसुहिरण्ये सुशिल्पे अरे तस्या जो न विहासा दयामि प्रथमा वागुसरथिना सुवर्णा देवौ पश्यन्तौ भुवनानि विश्वा अपिप्रयञ्चो धना वामिमाना होता राज्योतिः प्रदुषा दुषन्ता आदित्यैर्नो भारती वष्टुजज्ञो सरस्वती सह रुद्रैर्न आवीत इडोपहूता वसुभिः सजोखाज्ञन्नो देवीरमृते क्षुधत्त त्वष्टा वीरं देवकामं जजानत्वष्टुरर्वाजा यत आशुरश्वः त्वष्टेदं विश्वं भुवनं जजान बहोः कर्ता रामिह जक्षि होतः अश्वो घृते नत्मन्या समत्त उपदेवाम् अरेतुषः पाथ एतु वानस्पतिर्देवलोकं प्रजानन्नग्निना हव्यास्वदिता निवक्षत प्रजापतिस्तपसा वावृथानः सद्यो जातो दधिखे जज्ञा मग्ने स्वाहा कृते न हविखा पुरो गाजा हि साध्या हविरदन्तु देवाः जदक्रन्दः प्रथमं जायमान उद्यन्त समुद्रादुतवा पुरी खात श्येन श्रिया पक्षा हरिण श्रिया बाहु उपस्तुतियं महि जातन्ते अर्वन्ना जत्तेन दत्तन्त्रित एन मायुनगिन्द्र एनं प्रथमो अधियातिष्ठत गन्धर्वो अस्यारशनामगृभणात् सूरा दश्वं वसवो निरतष्ट आसिजमो अस्यादित्यो अर्वन्नासित्रितो गुह्येन व्रतेन
आशीषो मो न स माया विपृक्ता आहुस्ते त्रीणि दिविबन्धनानि त्रीणिता आहुर्दि विबन्धनानि त्रीण्यप्सु त्रीण्यन्तः समुद्रे उते वमे वरुणश्चन्त्यर्वन्यत्रात आहुतः परमञ्जनित्रं मा इमाते वाजिन्नवमार्जनानि मा शफा नाघुसनितुर्निधाना अत्राते भद्रारशना आपश्यामृतस्याजा अभिरक्षन्ति गोपाः आत्मानन्ते मनसा राधजानामवो दिवा पतयन्तं पतङ्गं मा शिरो आपश्यं पथिभिः सुगेभिररेणुभिर्जेहमानं पतत्रि अत्राते रूपमुत्ता मामापश्यं जिगीखमा णमिख आपदे गोः जदा मे मर्तो अनुभोगमा नडा दिद्ग्रासिष्ठ ओखधीरजिगः अनुत्वारथो अनुमृजो अर्वन्ननुगावो नुभगः कनेनम् अनुव्राता सस्तव सख्या मेयुरानुदेवा ममिरे वीर्जन्ते हिरण्यश्रृङ्गो यो अस्य पादा मनोजवा अवर इन्द्र आसीत देवा इदस्याः वीर्ज्यमायन्यो अर्वन्तं प्रथमो अध्यातिष्ठत ईर्मान्ता सह सिलिका मध्यमा सह शग्गु शूरणासो दिव्यासो अत्याः हग्गुंसा इव श्रेणिषो जतन्ते जदाक्षिखुर्दिव्या मज्यामश्वाः तव शरीरं पतयिष्णवर्वन्तव चित्तं वात इव धिराजीमान्ना तव शृङ्गाणि विष्ठिता पुरुत्रारण्ये खुजर्भुराणाचरन्ति उपप्रागाच्छसनं वाज्यर्वा देवद्री चा मनसा दीध्या नः अजः पुरो नीयते नाभिरस्यानुपश्चात्कवयो जन्तिरे भाः उपप्रागात्परमञ्जत्सधस्थमर्वाम् अच्छा पितरं मातरञ्च अद्या देवाञ्जुष्टतमो हि गम्या अथा शास्ते दाशुखे वार्जाणि समिद्धो अद्या मनुखो दुरोणे देवो देवान्यजसि जातवेदः आचव्वाह मित्रामहश्चिकित्वान् त्वन्दूतः कविरसि प्रचेताः तनु न पात्पथ अरेतस्य जानान् मध्वा समञ्जन् स्वदया सुजिह्वा मन्मानिधिभिरुत जज्ञा मृन्धन् देवत्रा चक्रेणुश्जध्वरन्नः नराशगो सस्या महिमा न मेखामुपस्तोखा मजजतस्या जज्ञैः जे सुक्रतवः शुचयो धियन्धाः स्वदन्ति देवा उभयानि हव्या आजुह्वा न ईड्यो वन्द्यश्चायाश्जग्ने वसुभिः सजोखाः त्वन्देवा नामसि जह्वहोता स एनान्यक्षि खितो जजीयान्ना प्राचीनं बर्हिः प्रदुषा पृथिव्या वस्तो रसिया वृज्याते अग्रे अह्नाम्मा
व्यप्राथाते वितारं वरीयो देवेभ्यो आदितयेस्यो नम्मा व्याचस्वातिरुर्वियाश्रयन्तां पातभ्यो न जनयः शुम्भमानाः देवीर्द्वारो बृहतिर्विश्वामिन्वा देवेभ्यो भवत सुप्रायणाः आसुखवायन्ति जजते उपाके उखासा नक्ता सदतान्नियो नौ दिव्ये जो खणे बृहति सुरुक्मे अधिश्रियज्ञो शुक्रा पीयूषन्दधाने दैव्याहोतारा प्रथमा सुवाचा मीमाना तृतीयं मनुखो जजथियै प्रचोदयन्ता विदथे खुकारु प्राची नञ्ज्योतिः प्रदुषा द्युषन्ता आनो तृतीयं भारती तु यमे त्विडा मानुखवादी हाचेतायन्ति तिस्रो देवीर्बारे हिरे दग्गुसियो नग्गो सारस्वती स्वापसाह सदन्तु जाइमे दियावा पृथिवी जानित्री रूपैरपिग्गो षद्भुवानान् विश्वा तामदियाहो तारिखितो जजीयान् देवन्त्वष्टा रामिह जक्ष विदुवान्ना उखा वासृजतमन्या समञ्जन् देवानां पाथ अरे तूथा हविगुखी वानस्पतिः शमिता देव अग्निः स्वादन्तु हव्यं मधुना घृतेन सद्यो जातोऽव्यमिमेता जज्ञामग्निर्देवाना मा भावत्पुरोगाः अस्या होतुः प्रादुश्चेतस्यव्वाच स्वाहा कृतज्ञो हविरदन्तु देवाः केतुं कृण्वन्न केतवे पेषो मर्जा अपेषसे समुखद्भिरजा यथाः जीमो तस्येव भवत् प्रतीकं जद्वर्मी जाति समदा मुपस्थे अनाविद्धया तन्वा जायत्वज्ञो सत्त्वावर्मणो महिमापि पर्तु धन्वना गा धन्वना जिञ्जये मधन्वना तीव्राः समदो जये मा धनुः शत्रोरपकामं कृणोति धन्वना सर्वाः प्रादुषो जयेम वक्ष्यन्ति वेदा गणे गन्ति कर्णं प्रियज्ञो सखायं पारिखस्व जाना जोखे वशिङ्क्ते वितताधिधन्वञ्ज्या इयज्ञो समने पारयन्ति ते आचरन्ति समने वजोखा मातेव पुत्रं विभृतामुपस्थे अपशत्रून्विधियाताज्ञोसंविधाने आर्तनि इमे विक्फुरन्ति अमित्रान्ना बह्वीनां पिता बहुरस्य पुत्रश्चुश्चाक्रेणोति समनावगत्या इखुधिः शङ्काः पुरितानाश्च सर्वाः पृष्ठे निनद्धो जयत् प्रसूतः रथे तिष्ठन्नयत् वाजिनः पुरो यत्र यत्र कामयति सुखारथिः अभिषूनां महिमानं पनायतमनः पश्चादनुयच्छन्ति रश्मयः तीव्रान् घोखान् कृण्वते वृखपाणयोष्वा रथेभिः सहव्वा जयन्तः अवक्रामन्तः प्रपदैरमित्रान् क्षीणन्त्युशत्रून् रानापव्यायन्तः
रथावाहनगो हवीरसियानामादित्रायुधन निहितामसियवर्मा तत्रारथामुपाशग्मगो सदेम विश्वाहावायगो सुमानसियामानाः स्वादुखगो सदाः पितरो वयोधाः कृच्छ्रेश्रिताः शक्तिवन्तो गभीराः चित्रसेना इखु बला अमृधराः सतो वीरा उरावो व्रा तसाहाः ब्राह्मणा सह पितरः सोम्या सह शिवेनोद्यावा पृथिवी अनेहसा पूखा नः पातु दुरिता दुरिता वृधो रक्षा मा किर्नो अघशग्नो स ईषत सुपर्णं वस्ते मृगो अस्या दन्तो गोभिः सन्नद्धा पतत् प्रसूता जत्र नरः सञ्चव्यचद्रावन्ति तत्रास्मभियामिखवः शर्म जग्गो सन्ना ऋजिते परिवृङ्धिनोष्मा भवतु नस्तनुः सोमो अधिब्रवीतु नो दितिः शर्म जच्छतु आजङ्घन्ति सान्वेखाञ्जघनाम् उपाजघ्नते अश्वाजनिप्रचेतसोऽश्वान्सामत्सुचोदया अहिरिबभोगैः प्रचेति वा हुञ्ज्याय हेतिं परिवाधमानः हस्तघ्नो विश्वावयुनान् विद्वान् पुमान् पुमाघोसं परिपातु विश्वतः वनस्पते वीड्वङ्गो हि भूया अस्मत्सखा प्रतरणः सुवीरः गोभिः सन्नद्धो आसिवीडायस्वास्थाता ते जयतु जेत्वानि दिवः पृथिव्याः प्रचोज उद्भृतं वनस्पतिभ्यः प्रजाभृतज्ञो सहः अपामोज्मानं परिगोभिरावृतमिन्द्रस्य वज्रज्ञो हविखारथं जज इन्द्रस्य वज्रो मरुता मनीकं मित्रस्य गर्भो वरुणस्य नाभिः सेमान्नो हव्यादातिञ्जुखाणो देवरथप्रतिहव्या ग्रेभाय उपश्वासाय पृथिवीमुतदियां पुरुत्रा ते मनुतां विष्ठितं जगत सदुन्दुभे सजूरिन्द्रेण देवैर्दूराद्दवी यो अपसेध शत्रून्न आक्रन्दयवलमोजो न आधानिष्टनिः दुरिता वा धमानः अपप्रोथ दुन्दुभेदुच्छुना इत इन्द्रस्य मुष्टि रासिव्वीडयस्व आमोराजप्रत्यावर्तये महाकेतुमद्दुन्दुभिर्वावदीति सामश्वापर्णाश्चरन्ति नो नरोऽस्मा कमिन्द्ररथिनो जयन्तु आग्नेयः कृष्णग्रीवः सारस्वती मेखीव भ्रुः सौम्यः पौष्णः श्यामः शितिपृष्ठो बारेहस्पतियः शिल्पो वैश्वादेव ऐन्द्रो रुणो मारुतः कल्माख ऐन्द्राग्नः सग्गुहितो धो रामः सावित्रो वारुणगो कृष्ण एकशीतिपात्पेत्वः अग्नये कवते रोहिताञ्जिरा नड्वा नधो रामौ सावित्रौ पौष्णौ रजतनाभिवैश्वदेवौ पिशङ्गौ तु परौ मारुतः
कल्माख आग्नेयः कृष्णो जाहा सारस्वती मेखी वारुणा पेत्वाः अग्नये गायत्रा यत्रिव्रेतेराथन्तरायाष्टा कपाल इन्द्रायत्रैष्टुभाय पञ्चदश यबार्हतायैकादश कपालो विश्वेभ्यो देवेभ्यो जा गतेभ्यः सप्तदशेभ्यो वैरूपेभ्यो द्वादश कपालो मित्रावरुणाभ्यामानुष्टुभाभ्यामेकविघ्नो शाभ्यां वैराजाभ्यां पायस्या बृहस्पतये पाङ्क्तायत्रिणवाय शाक्वाराय चरुः सवित्र औष्णिहायत्रायस्त्रिगुंशाय रैवतायद्वादश कपालः प्राजापत्यश्चारु रादित्यै विष्णुपत्न्यै चारुरग्नाये वैश्वानरायद्वादश कपालोऽनुमत्या अष्टा कपालः हरिः ॐ मा इति श्रीवाजसनेयसंहितायाम् एकोनत्रिंशोऽध्यायः श्रीवेदपुरुषाय नमः।